ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात्। तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि
तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्।
ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि
तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्। ॐ अस्वत्स्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्।
ॐ अश्वत्थध्वजाय विद्महे पाशहस्ताय धीमहि तन्नो सूर्यः प्रचोदयात् तन्नो सूर्यः प्रचोदयात्।